बिडालस्यासि नाकायात्पातयामास वै शिरः दुर्धरम् दुर्मुखञ्चोभौ शरैर्निन्येयमक्षयम् संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण तान् गणान् कांश्चित्तुण्डप्रहारेण क्षुरक्षेपैस्तथापरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याम् च विदारितान् वेगेन नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्यप्रमथानेकमभ्यधावत सोऽसुरः सिंहम् हन्तुम् महादेव्यः कोपञ्चक्रे ततोऽम्बिका सोऽपि कोपान्महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्याम् च वेगभ्रमणविक्षुण्णामहीतस्य विशीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डम् खण्डम् ययुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाध्मातमापतन्तम् महासुरम् दृष्ट्वा सा चण्डिकाकोपम् तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशन्तम् बबन्धमहासुरम् तत्याजमाशिषम् रूपम् सोऽपि बद्धो महामृधे ततः सिंहोऽभवत्सद्यो यावत्तस्याम्बिकाचिरः छिनत्ति तावत्पुरुषः खड्गपाणिरदृश्यत तत एवाचु देवी च छेदसायकैः खड्गचर्मणा ततः सोऽभून्महागजः